दशमस्कन्धः अथ चतुर्थोऽध्यायः श्रीशुकोवाच बहिरन्तःपुरद्वारः सर्वाः पूर्ववदावृताः ततो भारध्वनिं कृत्वा ग्रहपालाः समुत्थिताः एततो नमुपव्रज्यते भक्त्या गर्भजन्मतः आदत्योभोगराजाय प्रतीक्षते सकल्पादो नमुत्थाय कालोऽयमिति विह्वलः स्खलन्मुक्तमूर्धजः तमाहभ्रातरं देवी कृपणाकरुणं सते सुषेयं तव कल्याणश्रियं मामन्तुमर्हसि बहवो हिंसिता भ्रातस्थितपावकोपमाः त्वयादैव निसृष्टेन पुत्रिकैकाग्रदीयता रङ्गाङ्गैक्यपरजादीनाहतसुखा प्रभो दातुमर्हसि मन्दाय अङ्गे मां धर्मां प्रजा श्रीशुकोवाच उपवच्यात्मजामेवं मृदत्यादीनकीनवत् याति तस्माविनिर्भज्य हस्तारादिच्छते खलः तां गृहीत्वा चरणयोः जातमाक्रान्तसुताम् अबोधयच्छिला पृष्ठे स्वार्थोन्मूलितसौहृदः सा तत्रस्तात्ममुत्पत्य सद्यो देवीं गता अदृश्यतामिदं विष्णोः साधुकाशिका महाभुजा दिव्यस्तकम्बरालेपरत्नाभरणभूषिता धनुर्शूले धर्मासि चन्द्रचक्रगदाधरा सिद्धचारणगन्धर्वे अक्षरैर्किन्नरो उपाहृतोर्बलिभिः स्तूयमानेनमब्रवीत् किं मया हतया मन्वचातः खलु लवाङ्गकृत् यत्र क्ववापुशत्रुहो माहिंसे कर्मणां वृथा इति प्रभाषितं देवी माया भगवती भुवि ओह नामनिकेतेषु बहुनामा बभूवः तया विहितमागम्यहंसः परमविस्मितः देवकी वसुदेवं जगमुच्य प्रश्वितो ब्रवीत् अहोभगिन्यो भाममया मां पतपात्मना पुरुषादिवापत्यं बहवो हिंसिताः सुताः सत्त्वं त्यक्तकारुण्यस्त्यक्तज्ञातिसुहृत्फलः आल्लोकान्वेगमिष्यामि ब्रह्मरेव प्रदश्वसन् देवमभ्यनृतं दक्षिणमर्त्या एव केवलम् वेदृष्टं पादहं वापः स्वसोऽन्यहतवाञ्छिषून् आशोदितं महाभागो आत्मजान् सकृताम्बुजः जन्दवो न सदे तत्र दैवाधीनास्तदासते भुवि भौमानि भूतानि यथायान्त्यपलान्ति च नायमात्मा प्रतीते विपर्येण यथैव भूः यथानेकं विलोभेदो यथा आत्मा विपर्ययः देहयोगवियोगौ च संस्मृतिर्न निवर्तते तस्माद्भद्रे स्वतनयान्मया व्यापादितानपि मानुषोऽयतः सर्वस्वकृतं विन्दते वशः यावद्धतोऽस्मि हन्तास्मीत्यात्मानं मन्यते स्वकृत् तावत्तदभिमन्यात्नो बाध्यबाधकमायिमात् श्वधर्ममदौराज्ञं जाधवो दीनवत्सलाः इत्यत्वा श्रुमुखपादो श्यामलस्रोधाग्रहेत् मोक्षयाः समिलया विश्वम्भकन्यकाखिला देवते वसुदेवं जगर्षयन्नात्मसौहृदं प्रापस्समनन्दस्वच्छात्वारो सञ्जतेनति वसुदेवस्तत्रहस्तितमोवाचः एवमेतन्महाभाग यथा वदसि देहिना अज्ञानप्रभवाहन्ति सुपरे विहितायतः शोकहर्षभयत्येजलोभमोहमदान्विताः विभो ग्रन्थं न पश्यन्ति भावेद्भावं पृथक् गृहः श्रीशुकोवाच कंस एवं प्रसन्नाभ्यां विशुद्धं प्रतिभाषितः देवके वसुदेवाभ्यामज्ञानो विषग्रहम् तस्यां राज्ञां विनीतायां कंसः आहूय मन्त्रिणः तेभ्यः गच्छतत्सर्वं विलुप्तं योगनिद्रया आकर्ण्यबन्धुर्गदिनं तमुत्सुदेव शत्रवः देवानुदिनावर्षादिवेयानादिकोविदाः एवं चेतरि भोजेन्द्रपुरग्रामप्रजाभिषो अनिर्दृशा निर्दृशानि च हनिष्यामोऽपि किमुद्यमेन करिष्यन्ति देवाः समरधीरवः
नित्यमुद्विग्नमनसो घोषे धनुषस्तव अस्यस्ते जगद्भ्रातृर्यमाणाः समन्वितः जिजीविषवपुत्रस्य पलायनपराययोः हे चक्राञ्जलयो वीणान्यस्तशस्त्रहतोऽसः मुक्तवत्सशिखाख्ये चिद्वीकास्मरिति वादिनः रक्तं विस्तृतशस्त्राः सान्विदधान्वयसंवृतान् आज्ञासक्तविमुखान् भक्तचापानयुध्यतः किं क्षेम शूरैर्विबुधैः असंयुगविलक्षणैः प्रहोदिशामिह्मर्णा सम्पुना पावनौकसा किमिन्द्राणीर्वीर्येण ब्रह्मणा वा तपस्विता तथापि देवास्तापज्ञां नोपेक्षामि मन्महे ततस्तन्मूलधनेन युक्त्वा स्माननुव्रतान् यथामयोऽङ्गे समुपेक्षितो नृभिः न शक्यते रूढपदश्चिकित्सितम् यथेन्द्रियभ्याम उपेक्षितस्तथा त्रिपुर्महान् बद्धबलो न चाल्यते मूलं विष्णुर्देवानां यत्र धर्मः सनातनः तस्य ब्रह्मणो वृन्दास्तपो यज्ञाः सदक्षिणाः तस्मात् सर्वात्मना राजन् ब्राह्मणान् ब्रह्मवादिनः तपस्विनो यज्ञशीलाः विप्रागावश्चरेकाश्च तपःसत्यं तमश्रमः श्रद्धया तपस्तः सहस्रसुराध्यक्षो हरिसुरनिर्दुराशयः तन्नो देवताः सर्वाः अयमेतद्दुरोपायो विदुषीणां विहिंसनं श्रीशुक उवाच एवं दुर्मन्त्रिवृत्तं सः ब्रह्महिंसामिदं मेने कालपाशावतोऽसुरः सन्विश्वसाधुलोकस्य कदने कदनप्रियान् कामरूपधरान् दिक्षुताभवान् ते वेदप्रकृतयः तमसा मूढचेतसः सदा विद्वेषमा